ओम उमादेव्यै नमः ओम कात्यायनीदेव्यै नमः ओम कालीदेव्यै नमः ओम ऐमादेव्यै नमः ओम ईश्वरीदेव्यै नमः ओम शिवादेव्यै नमः ओम भवानीदेव्यै नमः ओम रुद्राणीदेव्यै नमः ओम सर्वाणीदेव्यै नमः ओम सर्वमंगलदेव्यै नमः ओम अपर्णादेव्यै नमः ओम पार्वतीदेव्यै नमः ओम दुर्गादेव्यै नमः ओम मृणालिदेव्यै नमः ओम अंबिकादेव्यै नमः ओम श्री महागौरी देवताभ्यो नमः पुष्पपूजां समर्पयामि। ओके पुष्पाలు ఆపండి। परस्पर्दिव्यै नानागन्धै संसम्मितमाग्रेयं सर्वदेहानां धूपाय मृतदेवतां धूपमाग्रयामि। అగరబత్తులు చూపించండి। గౌరీదేవికి ఎడమ చేత పట్టుకొని కుడి చేత చూపించాలి। धूपमाग्रयामि वेदादिवर्णसम्भूतं नागरूपं निरामयम् अज्ञानतिमिरस्यार्कं घण्टानादम्।